नमस्ते प्रिय प्रेक्षकाः। अत्र ज्योतिषविषये अत्र कल्याणवर्मणः सारावली इति ग्रन्थात् समुद्धृतः चतुर्ग्रहयोगफलनिरूपणमेव अहमत्र करोमि। अत्र चतुर्ग्रहयोगे केन्द्रग्रहाः आदित्यः, चन्द्रः, शुक्रः, शनिश्च भवति। अत्र द्वौ शुभग्रहौ चंद्र शुक्रौ द्वौ शुभग्रहौ द्वौ पावग्रहौ सूर्य सौरी च भवन्ति। येषां चतुर्णां ग्रहाणां योगाद् जातः पुमान् कीदृशः भवति इति चिन्तामेव निरूपणमेव अत्र आचार्यः करोति। भवन्तः श्लोकं पठन्तु। वनिता सदृश आचारः पुरस्सरः अत्यंत दुर्बल शरीरः भीरु सर्वत्र भवेद् अर्केन्दु सिदासिदैः सहितैः। अतः श्लोकस्य सारांशः एव अहमत्र विशदीकरोमि। सः जनः नरः वनिता सदृश आचारयुक्तः भवति। वनितानां सदृशः आचारः यस्य सः वनिता सदृश आचारः सः वनितातुल्य प्रकृतिः अथवा वनिता आचार प्रकृतिश्च भवतीत्यर्थः। आधुनिककाले अस्य समूहे समाजे वयं बहून् पुरुषान् पश्यन्ति। ते हिजड अथवा ट्रान्स्जेंडर रीत्या वेशभूषादिं कृत्वा एव समाजे ते रङ्गे प्रविशन्ति। अधुना सामूहिक समाजमाध्यमद्वारा ईदृश पुरुषान् वयं पश्यामः। अतः एव अत्र आचार्यः वनिता सदृश आचारः इति एव वदति। अस्य अर्थः ईदृशरीत्या व्याख्यानं करोमि च। पुनः सः पुरस्सरः भवति। पुरः सरति इति पुरस्सरः सः अग्रगामी भवति इत्यर्थः। अस्य शरीरस्य सविशेषता का भवति? सः अत्यन्त दुर्बल गात्रः भवति। अत्यन्तं दुर्बलं शरीरं यस्य सः अत्यन्त दुर्बल शरीरः सः दुर्बलगात्रः भवति इत्यर्थः। सः सर्वत्र भीतश्च भवति। सः भीरुः भवति। सदा भीरुः भवति। सः अभीरुः न भवति। अत्र चतुर्ग्रहाणां योगः समीचीनरीत्या आचार्येण न प्रतिपादितः। समीचीनयोगः न भवति। असमीचीनयोगः एव येषां ग्रहाणां योगे जातः पुरुषः इत्यर्थः। धन्यवादः।